साधनमिति साधनमेवावरुन्धे श्रीदेवाते पुनर्निवेद्याः क्षेमो वै राष्ट्रस्य सेतो वातः क्षेममेवावरुन्धे महागणपति प्रसाद प्रसिद्धिरस्तु हिरण्यगर्भ गर्भस्थम् हेमबीजम् दिवावसोः अनन्तपुण्य फलतम् अतः शान्तिम् प्रयच्छमे अवाभ्याम् संकल्पित शिरडिसाई प्रतिष्ठापन दिने आदित्यादि नवग्रह सिद्धलक्ष्मी समेत वल्लभ महागणपत्यादि सपरिवार देवता जप होम आरंभ मुहूर्त शुभ मुहूर्तदा सिद्ध्यर्थम् यत्किञ्चित् गृहप्रीतिकर हिरण्यदानम् आदित्यादि नवग्रह देवताः प्रीतिम् कामयमानः तुभ्यमहं संप्रददे नमः नमः ॐ अनया दक्षिणया आदित्यादयः प्रियन्ताम् अनया दक्षिणया आदित्यादयः प्रियन्ताम् अनया दक्षिणया आदित्यादयः प्रियन्ताम् अनया दक्षिणया आदित्यादयः प्रियन्ताम् गुरुभ्यो नमः हरिः ॐ सुमुखं सपरिवारं महागणपतिं स्वसानं प्रतिष्ठापयामि क्षेमाय पुनरागमनाय च परायं ब्रह्मणां ब्रह्मणां जयधराजं ब्रह्मणां ब्रह्मणो ब्रह्मणो ब्रह्मणां जयधराजं जयधराजं ब्रह्मणां ब्रह्मणः जयधराजमिति जयधराजं ब्रह्मणां ब्रह्मणो ब्रह्मणो ब्रह्मणां ब्रह्मणां ब्रह्मणस्पदे वदे ब्रह्मणो ब्रह्मणां ब्रह्मणां ब्रह्मणस्पदे ब्रह्मणस्पदे वदे ब्रह्मण ब्रह्मणस्पदावदे ब्रह्मणा ब्रह्मणस्पदा पदावदे पदानो नापदे पदानः आनो नार शृण्व शृण्व नार शृण्व न शृण्व सह आचार्यं त्वामृणे तोष्मि करिष्यामि सर्वेभ्यः ब्राह्मणेभ्यः नमो नमः यूयं जप होम कर्म कुरु त्वं वयं कुर्मः वेदपारायण जपकर्मणि सर्वेभ्यः ब्राह्मणेभ्यः नमो नमः वेदविभ्यो नमः यूयं वेदपारायण जपं कुरुत्वा वयं कुर्मः